ఓం హాగణాధిపతి నమ శ్రీ గురుభ్యోన శ్రీ మాత్ర శ్రీ దక్షిణామూర్తి స్తోత్రం దక్షిణామూర్తి స్తోత్ర పారాయణం చేయడం వల్ల అపమృత్యువు దరిచేరదు దక్షిణామూర్తిని ఆరాధించే వారికి సంపదలకు పొద ఉండదు ఈ స్తోత్ర పారాయణంతో అజ్ఞానం తొలగిపోయి జ్ఞానం కలుగుతుంది కష్టాలకు ప్రధాన కారణం గురుగ్రహ బలం లేకపోవడం వలన ఈ దక్షిణామూర్తి స్తోత్రాన్ని ప్రతినిత్యం పారాయణం చేయడం వలన గురుగ్రహ బలం పెరిగి కష్టాలు బాధలు తెలిగిపోతాయి మన పాపాలను కూడా నశింపచేస్తుంది విద్యా బుద్ధులు వాళ్ళు తప్పనిసరిగా దక్షిణామూర్తి ఆరాధన చేయాలి జ్ఞానం కోరుకునే వాళ్లకు జ్ఞానాన్ని ప్రసాదించి మళ్లీ జన్మ లేకుండా మోక్షాన్ని సైతం ప్రసాదించే స్వామి దక్షిణామూర్తి శ్రీ దక్షిణామూర్తి స్తోత్రం विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यस्साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये न म श्रीदक्षिणामूर्तये यस्यान्ततिवाङ्कुरो जगदितं प्राज्ञर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्रचित्रीकृतम् मायावीव विजृम्भयत्यपि महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते वेदवचसा यो बोधयात्याश्रितान् यस्साक्षात्करणाद्भवेन्न पुरना वृत्तिर्भवा भोधिनौ तस्मै श्रीगुरुमूर्तये न म श्रीदक्षिणामूर्तये नानाछिद्रघटोधरस्थितमहादीपप्रभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिःस्पन्दते जानामीति तमेव भान्तमनुभाते तत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः श्रीबालान्धजडोपमास्त्वहमिति भ्रान्ताभृशं वादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसदृशो मायासमाच्छादना सन्मात्रः यो भूतुः सुशब्दपुमान् प्रागस्वाप्समितिं स्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये बाल्यादिष्वपि जाग्रदादिषु तथा सर्वास्ववस्थास्वपि व्यावृत्ता व्यावृत्तास्वनुवर्तमानमहमित्यन्तः स्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजता यो मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया स्वस्वामी सम्बन्धतः शिष्यचार्यतया धदैव पितृ पुत्राध्यात्मना भेदतः स्वप्ने जागृतिवाय एष पुरुषो माया परिभ्रामितः तस्मै श्रीगुरुमूर्तये न इदम् श्रीदक्षिणामूर्तये भूरम् वांसनलो अनिलो अम्बरमहर्नाथोहिमांशुपुमा इत्याभाति चराचरात्मकमिदं यस्तैव मूर्त्यष्टकम् नान्यत्किञ्चन विद्यते विमृशतां यस्मात् परस्माद्विभो तस्मै गुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये सर्वात्मत्वमिति यस्मादमुष्मिन्स्तवे. यस्मादमुष्मिंस्तवे तेनाश्वश्रवणात्तदर्थमनना ध्यानाच्च सङ्कीर्तना सर्वात्मत्वमहाविभूतिसहितं शादीश्वरत्वं स्वतः सिद्धेतत्पुनष्टदा परिणतं चैश्वर्यमव्याहतम् इति श्री आदिशङ्कराचार्यविरचितं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम् सर्वं श्रीशिवार्पणमस्तु